స్థానాంతర కోశాల కరచాల अस्तु आरंभं कुर्मः। येनाक्षरसमां यमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। वयं अन्तिमे वर्गे ह्यः स्थानान्तगोशालखरशालाच्च इति सूत्रपर्यन्तं वयं पठितवन्तः। तदनन्तरम् अग्रिमं सूत्रं वत्सशालाभिजिदश्वयुक्षतभिषजो वा इति सूत्रम्। वत्सशाला अभिजित श्वयुक् शतभिषजः इति अस्ति तत्र। किं किमस्ति वत्सशाला? तदनन्तरं वत्सशाला अभिजित श्वयुक् शतभिषज शतभिषजः वा इति तत्र वस्तुतः द्विपदं सूत्रं। के के शब्दाः तत्र सन्ति? वत्सशाला अभिजित् अश्वयुज् तद् मिलित्वा श्वयुक् इति वत्सशालाभिजितश्वयुक् इति अस्ति। वत्सशाला अभिजित् अश्वयुक् शतभिषक् शतभिषक् शतभिषज् इति अस्ति मूलशब्दः। शतभिषक् शतभिषजौ शतभिषजः इति सिद्धरूपं जकारान्तशब्दः। इत्येतेभ्यः इत्यर्थः के के शब्दाः? वत्सशाला अभिजित् अश्वयुज् शतभिषज् एतेभ्यः शब्देभ्यः जातार्थस्य जातार्थस्य लुक् वा स्यात् विकल्पेन भवति इत्यर्थः। जातार्थे यः पूर्वोक्तलुक् प्रत्ययः नित्यमासीत् अत्र विकल्पेन भवति इत्यर्थः। लुक् विकल्पेन स्यात् इत्यर्थः। जातार्थस्य लुक् विकल्पेन भवति इत्याशयः। तत्र पश्यतु पुनरेकवारं किं किमस्ति। अश्व एतद् वत्सशाला अभिजित् अश्वयुक् शतभिषज् एतेभ्यः शब्देभ्यः किं भवति? इत्येतेभ्यः परस्य एतेभ्यः परस्य जातार्थस्य तथितप्रत्ययस्य लुक् लोपः विकल्पेन स्यात् इति। विकल्पेन तस्य लोपः स्यात् इत्यर्थः। विकल्पेन लुक् लोपः स्यात् इत्यर्थः। तर्हि तत्र विकल्पेन लुक् लोपः विहितः। अस्तु पश्यतु के के शब्दाः भवन्ति इति वयं पश्यामः। तत्र प्रथमः शब्दः अस्ति वत्सशाला इति शब्दः। वत्सशाला इति शब्दः। वत्सशाला इत्युक्ते कः अर्थः? वत्सशाला इति वत्सशालायां वत्सानां शाला। वत्सानां शाला इत्युक्ते यत्र वत्सः इत्युक्ते यदा गवाम् अपत्यानि शिशवः वत्साः भवन्ति तान् यत्र स्थापयति तद् वत्सशाला इति। तत्र जातः इत्यर्थे वत्सशालायां जातः। वत्सशालं वस्तुतः वत्सशालमिति अस्ति। क्षम्यताम्, अहं ह्यः अपि तदुक्तवान्। तत्र
नपुंसकलिङ्गं भवति वत्सशालम् इति अस्ति तत्र वत्सशाले जातः इति विग्रहवाक्यं वत्सशाले जातः इति विग्रहवाक्यं वत्सशाले जातः इत्यर्थे वत्सशालशब्दात् अण् प्रत्ययः अण् प्रत्ययः भवति चेत् वत्सशाला अ अण् भवति तस्य अनेन सूत्रेण लुक् लोपः भवति वत्सशाला अभिजित अश्वयु चतुर्विषजौ वा इति सूत्रेण वैकल्पिक लुक् विकल्पेन लुक् लोपः तर्हि रूपद्वयं तर वत्सशालशब्दात् अण् प्रत्ययः अण् प्रत्ययस्य लुक् लोपः लुक् लोपे सति वत्सशाला इत्येव भवति तस्मात् रूपम् अभवत् प्रातिपदिकं वत्सशाला सुप्रत्ययरूपे विसर्गे वत्सशालः इति वत्सशाले भवः इति अत्र अस्मिन् सूत्रे अनुवृत्तिमया न उक्ता वस्तुतः किमपि नास्ति पूर्वोक्तमेव लुक् अनुवर्तते तत्र जातः इति अनुवर्तते अन्य सर्वं समानं अण् प्रत्ययस्य लुक् लोपे वत्सशालः इति रूपम् अण् प्रत्ययस्य लुक् लोपः यदि न भवति वैकल्पिकं तर्हि वात्सशालः इति रूपं भवति वत्सशालशब्दात् अण् प्रत्ययः भवति अण् प्रत्यये आदिवृद्धिः भवति तर्हि वत्सशाला इत्यस्य स्थाने वात्सशाला इति भवति यस्यति च इति अकारलोपः वात्सशाल अ वात्सशाल इति रूपं भवति वात्सशालः इति रूपं भवति अन्यानि उदाहरणानि एवमेव अस्माभिः ज्ञातव्यानि अन्य द्वितीयम् उदाहरणमस्ति अभिजित् इति अस्ति अभिजित् इत्युक्ते श्रवणनक्षत्रस्य अपरनाम अस्ति अभिजित् अभिजित् इति अस्ति अभिजित् मुहूर्तम् इत्यपि अस्ति यदा ज्योतिषां ज्योतिषे शास्त्रे अभिजित् मुहूर्ते इति विवाहस्य इत्यादिकं पत्रिकायां दृश्यते अभिजित् मुहूर्तम् इति अहं न जानामि तस्मिन् विषये मम ज्योतिषज्ञानं नास्ति तत्र श्रवणनक्षत्रस्य पर्यायशब्दोऽपि अस्ति अभिजित् इति नक्षत्रवाचकशब्दः एषः तर्हि एतस्य अर्थः अस्ति विग्रहवाक्यम् एवं भवति अभिजिति जातः इति अभिजिति जातः अभिजित् इति तकारान्तशब्दः तर्हि अभिजिति इति सप्तमी एकवचनम् अभिजिति जातः इत्यर्थे अभिजित् इति नक्षत्रे जातः अभिजित् इति नक्षत्रम् अभिजित् नक्षत्रे जातः इत्यर्थे तत्र किं भवति अभिजिति जात अभिजिति जातः इत्यर्थे अभिजित् शब्दात् अण् प्रत्ययः अण् प्रत्ययस्य यदि प्रथमं तु अण् प्रत्ययस्य लुक् लोपः भवति लुक् लोपः भवति चेत् तत्र किं भवति अभिजित् इत्येव भवति तकारान्तशब्दः अभिजित् इत्येव यदि लुक् लोपः न भवति चेत् आभिजित इति रूपं भवति आभिजित इति रूपं भवति एवं रूपद्वयं भवति एकं तु अभिजित् इति लुक् लोपपक्षे अभिजित् इति रूपं लुक् लोप अभावपक्षे आभिजितः इति रूपं भवति अभिजिति जातः अभिजितः अभिजित् इति पश्यतु अत्र अत्र दत्तमस्ति मनोरमायां रूपाणि दत्तानि सन्ति अश्वयुजः जातः इत्यर्थे अश्वयुजः इत्यपि रूपमस्ति अश्वयुक् इत्यपि लुक् लोपपक्षे अश्वयुक् इति रूपं लुक् लोप अभावपक्षे अश्वयुजः इति रूपं भवति आदिवृत्ति इत्यादिकं भवति एक इतोपि तत्र एकं विशिष्टम् अस्ति एकं वार्तिकं जातार्थे प्रतिप्रसूतः अण् वा डित् वक्तव्यः अतिदेशवार्तिकमस्ति अण् इति प्रत्ययः अण् इति प्रत्ययस्य डित्वम्
आरोपयति डकारयित्वत् इति करोति डित्वत् भवति डित्वक्तव्यः इति डित्वक्तव्यः इति डित्वत् भवति इत्यर्थः डित्वत् भवति इति डकारः इति यदा भवति तथा भवति इत्यर्थः अतिदेशः अतिदेशः क्रियते अर्थात् अण् अस्ति अण् डित् नास्ति अण् तु णित् अस्ति परन्तु अण् प्रत्ययः प्रत्ययं कथं चिन्तनीयं कथं द्रष्टव्यम् इति वदति डित्वत् डित्तिव द्रष्टव्यं भवति इति पश्यति तर्हि डित् भवति चेत् यद् ये नियमाः भवन्ति ते सर्वे नियमाः अत्रापि भवन्ति इत्यर्थः कस्य अणः प्रतिप्रसूतः अण् प्रतिप्रसूतः अण् इत्युक्ते किम् अस्ति अत्र प्रतिप्रसवः इति भवन्तः जानन्ति प्रतिप्रसवः नाम कश्चन विधिः तस्य कश्चन अपवादविधिः तस्य अपवादस्य पुनः अपवादः भवति चेत् प्रतिप्रसवः इति उच्यते तस्य तदेव प्रतिप्रसूतः अण् इति प्रतिप्रसूतः अण् इति कथं भवति इत्युक्ते तत्र प्रथममस्ति औत्सर्गिक अण् उदाहरणं पश्यतु जात शतभिषक् इति शब्दः शतभिषक् इति शब्दः शतभिषज् इति मूलशब्दः शतभिषज् इति मूलशब्दः नक्षत्रवाचकशब्दः शतभिषजि जातः इत्यर्थे शतभिषजि जातः शतभिषज् इति शब्दः नक्षत्रवाचकः शब्दः तत्र किमस्ति इत्युक्ते शतभिषज् इति शब्दे तत्र औत्सर्गिकः अण् प्रत्ययः भवति तत्र सामान्य अण् प्रत्ययः तत्र जातः इत्यर्थः वस्तुतः परन्तु तद् महत्वपूर्णं कालाठञ् इति ठञ्ञपि भवति तत्र तर्हि ठञ् आरम्भः ठञ् कालाठञ् ठञ्ञप्रत्ययस्य किं भवति सन्धिवेलादिसूत्रेण किं भवति तत्र अण् प्रत्ययः भवति तर्हि किं भवति इदानीं प्रथमम् औत्सर्गिकः अण् तस्य स्थाने कालाठञ् इति ठञ् प्रत्ययः पुनः तस्य स्थाने सन्धिवेलादि इति सूत्रेण अण् प्रत्ययः तर्हि यदा फस्ट् स्टेप् औत्सर्गिक अण् तत्र जातः सेकेण्ड् अपवादरूपेण कालाठञ् ठञ् प्रत्ययः तं बाधित्वा सन्धिवेला इति सूत्रेण पुनः अण् प्रत्ययः सः अण् प्रत्ययः प्रतिप्रसूतः अण् प्रत्ययः प्रतिप्रसवः भवति कारणं फस्ट् सेकेण्ड् तर्ड् स्टेप् प्रथमम् अण् तं बाधित्वा ठञ् तं पुनः बाधित्वा अण् तर्हि तत् तृतीयं यद् अण् अस्ति तद् वस्तुतः किमस्ति तत्र किं प्रतिप्रसवः इत्युच्यते तर्हि प्रतिप्रसूतः अस्ति सः अण् तस्य अणः कीदृशः भावः वक्तव्यः डित्वत् वक्तव्यम् इति उक्तं डित्वत् वक्तव्यम् इति तत्र पश्यतु अत्र सूत्रार्थ वार्तिकस्य अर्थः तत्र दत्तः अस्ति कालाठञ् इति ठञा निवर्तितः औत्सर्गिकः अण् सन्धिवेलादिसूत्रेण पुनरुत्थितो डित्वा वक्तव्य इत्यर्थः इति वार्तिकस्य अर्थः किञ्चित् भिन्नसम्प्रदायेण प्रतिपादितं पश्यतु कथ औत्सर्गिकः अण् केन निवर्तितः सः कालाठञ् इति ठञा निवर्तितः अर्थात् कालाठञ् इति सूत्रेण औत्सर्गिकः अण् पूर्वं निवर्तितः तर्हि तादृश औत्सर्गिकः अण् सन्धिवेलादिसूत्रेण सन्धिवेला ऋतुनक्षत्रेभ्यः इति सूत्रेण किं पुनरुत्थितः अपुनरागतः सः अण् पुनरागतः तर्हि सः अण् कथं चिन्तनीयं डित्वा वक्तव्यः
डित् प्रत्ययैव डित् प्रत्ययैव विकल्पेन वक्तव्यम् इति अर्थः। कुत्र अस्ति एतद् वार्तिकम्? उक्तं दृष्टं साम इति सूत्रभाष्ये इदं वार्तिकं दृष्टं। महाभाष्ये दृष्टं साम इति सूत्रसन्दर्भे आचार्येण पतञ्जलिना तत्र उक्तमस्ति एतद् वार्तिकम् इत्यर्थः। तर्हि इदानीं वयं प्रक्रियां पश्यामः। प्रक्रियायां कथं भवति? शातभिषः इति अण् प्रत्यये, शातभिषः अण् प्रत्ययः पुनरायाति खलु, तत्र किं भवति? शतभिषज् इति तिष्ठति। शतभिषज् अ शतभिषज् अ शतभिषज् अ इति स्थिते किं भवति? अण् प्रत्ययः, अण् प्रत्ययः भवति चेत् तत्र किं भवति? प्रथमम् अण् प्रत्ययस्य वैकल्पिकः लोपः, एकं रूपम् अण् प्रत्ययस्य वैकल्पिकः लोपः। तर्हि किं रूपं भवति? प्रथमं रूपं भवति। किं रूपम्? अण् प्रत्ययस्य एतद् रूपम् अत्र तृतीयरूपमस्ति, शतभिषक् इति रूपं भवति। कारणं शतभिषज् अण् प्रत्ययः, अनेन सूत्रेण विकल्पेन लोपः लुक् लोपः। तर्हि लुक् लोपपक्षे किं भवति? तत्र अण् प्रत्ययस्य लुक् लोपे शतभिषज् इति तिष्ठति प्रातिपदिकसंज्ञा। तत्र सुप्रत्यये प्रथमा एकवचने तत्र चकार जकारस्य कुत्वं भवति, तर्हि शतभिषक् इति रूपं भवति। तद् एकं रूपम् अण् प्रत्ययस्य लुक् लोपपक्षे। लुक् लोप अभावपक्षः, लुक् लोप अभावपक्षे तत्र पुनः रूपद्वयं भवति। किम्? एकं तु डित् पक्षः, अपरं तु डित् अभावपक्षः। कारण अण् प्रत्ययः यः अण् प्रत्ययः भवति तस्य अण् प्रत्ययस्य डिद्वद्भावः विकल्पेन भवति। तु विकल्पेन डिद्वद्भावः भवति चेत् डित् भवति चेत् कः किं भवति? तत्र टि लोपः भवति। डित्वत् पक्षे किं भवति? टि लोपः भवति। टि लोपः भवति चेत् किं भवति? तत्र तद् वदामि। तर्हि पश्यतु शातभिषः इति रूपं भवति तत्र। अण् भवति चेत् किं भवति? अण् प्रत्ययः, अण् प्रत्ययस्य डित्वद्भावः, डिद्वद्भावः भवति चेत् अनेन वार्तिकेन विकल्पेन डिद्वद्भावः, विकल्पेन डिद्वद्भावः भवति चेत् टि लोपः। शतभिषज् इति शब्दस्य टि इत्युक्ते अन्तिम अज्, श त भि ष ज इति अस्ति। तर्हि षकार उत्तर अकारः ज वर्णः एतयोः द्वयोः लोपः भवति। तर्हि किम् अवशिष्यते? श त भि ष अ, शाताभीष अ। पुनः आदिवृद्धि, आदिवृद्धि भवति चेत् कथं भवति रूपं? शातभिष, शातभिष इति रूपं भवति। तर्हि शातभिष अ, शातभिष सुप्रत्यये ऋत्वे विसर्गे शातभिषः इति द्वितीयं रूपं। तद् रूपद्वयम् अभवत्। अण् प्रत्ययस्य लुक् लोपपक्षे शतभिषक्, अण्लोपस्य लुक् लोपाभावपक्षे डिद्वद्भावपक्षे शातभक्षः शातभिषः। इदानीम् अण् प्रत्ययस्य लुक् लोपाभावपक्षे डिद्वद्भाव अभावपक्षे च द्वयं किं किमस्ति? अण् प्रत्ययस्य लुक् लोपाभावपक्षः प्लस् डिद्वद्भाव अभावपक्षे किं रूपं भवति? शातभिषजः इति रूपं भवति। शातभिषजः कथं? शतभिषज्, शतभिषज् अण् नकारस्य संज्ञालोपः, शतभिषज् अ आदिवृद्धि। तर्हि शातभिषज् अ, शातभिषज,
सुप्रते ऋत्वे विसर्गे शात भिषजः इति रूपं भवति। सो प्रथमतः अस्माभिः नोट् कृत्वा स्थापनीयं किं किं रूपत्रयं। प्रथमं शात भिषजः इति रूपं, तस्य किं वैशिष्ट्यं नाम अण् इत्यस्य लुक्लोभावः डिद्वद्भाव अभावे च शात भिषजः इति रूपं। वन् नंबर वन् किमस्ति शतभिषज इति शब्दाद् अण् लोप अभाव पक्ष अण् अणः लुक्लोप अभावे डिद्वत् भाव अभाव पक्षे च शतभिषजः इति रूपम् इति एकम्। द्वितीयं रूपमस्ति, द्वितीयं रूपमस्ति अण् प्रत्ययः, अण् प्रत्ययः प्लस् डिद्वत् भावः, अण् प्रत्ययः तथा डिद्वत् भावः द्वयम् अपि भवति। तर्हि अण् प्रत्ययः अनन्तरं डिद्वद्भावः च भवति चेत् शातभिषः इति रूपम्। तृतीयं रूपं किमस्ति, अण् प्रत्ययस्य लुक् लोपपक्षः, तर्हि शतभिषक् इति भवति, शतभिषक् इति भवति। एवम् एवं शतभिषक्शब्दात् एवं रूपत्रयं भवति तत्र जातः इत्यर्थे। शतभिषजि जातः, शतभिषज् इति नक्षत्रे जातः इत्यर्थे शातभिषजः इत्यपि रूपमस्ति, शातभिषः इत्यपि रूपमस्ति, शतभिषक् इत्यपि रूपमस्ति। एवं रूपत्रयं भवति इत्यर्थः। नक्षत्रेभ्यो बहुलम् इति अग्रिमं सूत्रं, नक्षत्रेभ्यो बहुलम्, नक्षत्रेभ्यो बहुलम् इति अग्रिमं सूत्रं। तत्र सूत्रार्थं पश्यामः वयं। ततः पूर्वं तत्र किमस्ति, लुक् इति अनुवर्तते पूर्वसूत्राद्, पूर्वसूत्राद् पूर्ववत् लुक् इति अनुवर्तते। तदनन्तरं पुनः तत्र जातः इति अनुवर्तते, तत्र जातः इति अनुवर्तते। शेषे तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च, एते सर्वे अधिकारः यथा पूर्वम् अत्रापि भवति। पुनः तत्र किं किं भवति, तत्र नक्षत्रवाचकेभ्यः शब्देभ्यः, नक्षत्रेभ्यः इत्युक्ते नक्षत्रवाचकेभ्यः शब्देभ्यः जादार्थप्रत्ययस्य बहुलं लुक् स्यात् इत्यर्थः। विकल्पेन लुक् स्यात् सर्वेभ्यः नक्षत्रवाचकप्रातिपदिकेभ्यः जातार्थप्रत्ययस्य, तत्र जातः इति तस्मिन् नक्षत्रे जातः इत्यर्थे यः प्रत्ययः भवति तस्य प्रत्ययस्य किं भवति, बहुलं लुक् स्यात्, बहुलं विकल्पेन लुक् लोपः स्यात्। इत्युक्ते सामान्यतः सर्वेभ्यः नक्षत्रेभ्यः तत्र जातः इत्यर्थे रूपद्वयं भवति। यदा उदाहरणं पश्यतु, रोहिणी नक्षत्रे जातः, रोहिणः अपि रूपमस्ति, रौहिणः इत्यपि रूपमस्ति। रोहिणी नक्षत्रे जातः इत्यर्थः, रोहिणी नक्षत्रे जातः इत्यर्थे रोहिण्यां जातः इति एकपदं, रोहिण्यां जातः इति विग्रहः, रोहिण्यां जातः इति विग्रहे रोहिण्यां जातः इति विग्रहे रोहिणीशब्दात्, रोहिणीशब्दात् उत्सर्गः, उत्सर्गः अण् प्रत्ययः, अण् प्रत्ययः रोहिणी अण् तत्र रोहिणी अ, रोहिणी अ रोहिणी आ इति भवति चेत् तत्र लुक् लोपः, तर्हि गौरी रोहिणी इति भवति। तत्र स्त्रीप्रत्ययः अस्ति ङीप् ङीष्, तत्र तत्र ङीष् प्रत्ययः अस्ति, उपसर्जनम् अस्ति इति कृत्वा तस्यापि लोपः भवति, निवृत्ति भवति, लोपः इति न वक्तव्यं, निवृत्ति भवति तस्य। षिद्गौरादिभ्यश्च इति सूत्रेण तत्र ङीष् अस्ति स्त्रीप्रत्यये, कारणम् अयं शब्दः रोहिणी शब्दः
गौरादिगण पठितः शब्दः गौरादिगणे अस्ति गिश गौरादिगणे अस्ति कः शब्दः तत्र वयं क्या दृष्टवन्तः तत्र नक्षत्राणो लुकि आदिवृद्धि निवृत्तौ तर्हि लुक् लोपः जातः तर्हि आदिवृद्धि न भवति लुक् तद्धित लुकि इति वयं ह्यः पठितवन्तः लुक् तद्धित लुकि इति सूत्रेण किं भवति स्त्रीप्रत्ययनिवृत्ति भवति तत्र किं भवति तत्र तत्र एवम् अस्ति रूहि रूहिण इति भवति रूहिण स्त्रीप्रत्ययनिवृत्तौ सति रूहिण इति रूपं भवति रूहिण इति सुप्रत्ययवृत्तिविसर्गे रूहिणः इति एकं रूपं भवति अपरं रूपं तु रौहिणः इति रूपं तत्र अण् प्रत्यये सति रौहिणः तत्र लुक् लोपः नास्ति तर्हि रोहिणी आ रोहिणी शब्दः अण् प्रत्ययः नकारस्य संज्ञालोपः रोहिणी आ यस्य इति च इति शब्दे सूत्रेण रोहिणी शब्दस्य ईकारस्य लोपः तर्हि रोहिण आ आदिवृद्धि रौहिण आ रौहिण इति भवति रौहिणः सुप्रत्ययवृत्ते विसर्गे रौहिणः अयं शब्दः रोहित इति शब्दस्यापि रोहिण इति रूपं भवति अयं शब्दः रोहिणशब्दः नास्ति इति मनोरमायाम् उक्तमस्ति न हि रोहितशब्दोऽयं वर्णविशेषवाचकः इति अयं नक्षत्रवाचकः शब्दः तत्र किन्तु रोहिणीशब्दः अयम् अव्युत्पन्नः नक्षत्रविशेषे रूढः इति मनोरमायां तत्र मध्ये काचित् चर्चा अस्ति कारणं तत्र वर्णादरुदात्तत्वोपदात्तो नः इति एकं सूत्रमस्ति खलु तत्र स्त्रीप्रत्ययप्रकरणे तस् अस्ति तत्र ङीपः निवृत्ति नकारोऽपि निवर्तेत इत्यादिकमस्ति तत्र कारण रोहितशब्दस्य स्त्रीत्वविवक्षायामपि रोहिणी इति शब्दः अस्ति भवन्तः जानन्तु रोहितः इति वर्णविशेषः वर्णवाची शब्दः रोहितः रोहितः इति रोहितवर्णस्य रोहितः इति शब्दः रोहित् तस्य स्त्रीत्वविवक्षायां तत्र ङीषु प्रत्ययः अपि भवति तकारस्य नकारादेशोऽपि भवति तथा रोहिणी इति अपरः कश्चन शब्दः अस्ति वर्णविशेषवाचि तर्हि सः शब्दः चेत् यदि ङीषु निवृत्ति भवति चेत् तेन सह तकारस्य निवृत्तिरपि भवति इति अस्ति परन्तु अत्र आचार्यः कथयति अयं शब्दः सः नास्ति अयं शब्दः वर्णविशेषवाची रोहिणीशब्दः नास्ति अयं शब्दः रोहिणी इति अव्युत्पन्न किमस्ति अव्युत्पन्नः नक्षत्रविशेषे रूढः इति शब्दः अस्ति सः शब्दः रोहिणीशब्दः व्युत्पन्नशब्दः अस्ति व्युत्पन्नशब्दः अस्ति एषः अयं शब्दः अव्युत्पन्नः शब्दः अस्ति इति रोहिणी इति द्विधा अस्ति इति तदा एकवारं अत्र मनोरमायाम् एतस्मिन् विषये किञ्चित् एकवारम् उक्तवान् पश्यन्तु तथा सति तकारस्य नकारोऽपि निवर्तेत इति न च वाच्यं न हि रोहितशब्दः वर्णविशेषवाचकः येन वर्णादनुदात्तात् इति ङीपः निवृत्तौ तकारोऽपि निवर्तेत निवर्तते किन्तु रोहिणीशब्दः अयम् अव्युत्पन्नः नक्षत्रविशेषे रूढः रोहिणीनक्षत्रे इति गौरादिपाठात् ङीष इति अस्तु तावत् पर्याप्तम् इदानीं तत्र जातः इति प्रकरणम् अत्र समाप्तमस्ति इदानीम् अग्रे अन्यप्रकरणानि भवन्ति अन्येषु अर्थेषु भिन्नभिन्नप्रत्ययाः भवन्ति कृतलब्धक्रीतकुशलाः इति अग्रिमं सूत्रम् तत्र जातः इति सूत्रात् तत्र इति अनुवर्तते तत्र जातः इति सूत्रात् तत्र इति अनुवर्तते
तत्र जातः इति सूत्रात् इतः पश्यतु भिन्न भिन्न अर्थे इदानीं भवति, इदानीं बहु वैरैटी अस्ति। एतावत्पर्यन्तं जातः जातः इति आसीत्, अत्र किञ्चित् भिन्नमस्ति। अत्र किं वदति, तत्र इति अनुवर्तते, तत्र इत्येव, तत्र इत्येव इति कस्मात् सूत्रात् अनुवर्तते? तत्र जातः इति सूत्रात् तत्र इति अनुवर्तते, जात इति न अनुवर्तते। शेष इति अधिकारः, शेष इति अस्ति शेष शैषिके अर्थे। तर्हि सप्तम्यन्तप्रातिपदिकात्, सप्तम्यन्तप्रातिपदिकात् किं भवति, सप्तमी समर्थप्रातिपदिकात् कृत लब्ध क्रीत कुशल, एतेषु चतुर्षु अर्थेषु किं भवति, यथा विहित प्रत्ययाः भवेयुः, यथा यथं स्युः इति। अर्थात् सप्तम्यन्तात्, सप्तम्यन्तात् अनादयः खादयश्च यथा यथं स्युः इति अर्थः। तत्र पश्यतु मनोरमाम् अहं दर्शयामि, मनोरमां मध्ये पश्यतु, तत्र जातः इत्यतः तत्र इति अनुवर्तते, तत्र इति अनुवर्तते। तत्र जातः इति तु निवृत्तम् इत्यर्थः, तत्र जातः इति सूत्रात् केवलं तत्र इति अनुवर्तते, जातः इति न, जातः इति निवृत्तम्। तथा च कृतः लब्धः क्रीतः कुशलः, चतुर्षु अर्थेषु, कस्मिन् कस्मिन्, क्रीतः लब्धः अनन्तरं कृतः अनन्तरं कुशलः, एतेषु चतुर्षु अर्थेषु किं भवति, सप्तम्यन्तात् अनादयः खादयश्च यथा यथं स्युः इत्यर्थः, योग्यानुसारं भवति इत्यर्थः। कुत्रचित् वयं जानीमः, वयं केचन काश्चन शब्दान् वयं पूर्वं पठितवन्तः, तेन कारणेन तत्र एकम् उदाहरणं पश्यतु भवन्तः, तत्र सृघ्णः, सृघ्णे कृतः, सृघ्णे लब्धः, सृघ्णे क्रीतः, सृघ्णे कुशलः इत्याद्यर्थे सृघ्णः इति शब्दः पश्यतु, सृघ्णे कृतः सृघ्णः, सृघ्णे लब्धः, सृघ्ण में कुछ तो मिला तो सृघ्णः, सृघ्णे क्रीतः तर्हि सृघ्णः, सृघ्णे कुशलः इति सृघ्णः इति अस्ति तत्र। एतेषु अर्थेषु औत्सर्गिकः अण्प्रत्ययः भवति, अण्प्रत्ययः भवति। अण्प्रत्यये किं रूपं भवति, सृघ्ण इति देशवाचकशब्दः, सृघ्ण इति कश्चन देशवाचकशब्दः, तस्मात् किं भवति, सृघ्णः इति रूपं भवति। सृघ्ण, सृघ्णशब्दात् अण्प्रत्ययः, अण्प्रत्यय आदिवृद्धि, सृघ्ण आ यस्य इति चेत् अकारलोपः, सृघ्ण आ सृघ्णः इति रूपं भवति, सौघ्नः इति भवति। तत्तावदेव वक्तव्यं, कृत लब्ध क्रीत कुशलाः एतेषु अर्थेषु चत्वारि, चत्वारः अर्थाः सन्ति, कृत लब्ध क्रीत कुशल इति। अग्रिमं सूत्रं प्रायभवः इति, प्रायभवः इत्युक्ते प्रायेण भवति इत्यर्थे, तत्र इति अनुवर्तते, शेषे इति अनुवर्तते, तत्र इत्येव, तत्र इति अनुवर्तते। तत्र किमस्ति, सप्तमी समर्थप्रातिपदिकेभ्यः प्रायः इति, प्रायः इत्यर्थे प्रायभवः, प्रायः भवति इत्यर्थे अनादिप्रत्ययाः भवन्ति, अर्थात् सामान्यतः भवति इत्यर्थः, प्रायः भवति, सर्वदा न भवति, सर्वदा न भवति, प्रायः भवति इत्यर्थे। यदा सृघ्ण, सर्वं सृघ्णमेव भवति अत्र, अन्यत् किमपि न स्यात्। पश्यतु प्रायभवः इत्यर्थे सप्तम्यन्तात् अनादयः खादयश्च यथा यथं स्युः इति तत्र किं तस्य सूत्रस्य अर्थः। पश्यतु तत्र सूत्रार्थः एवमस्ति, प्रायभवः तत्र इत्येव इति अर्थात् तत्र जातः इति सूत्रात् तत्र इत्येव अनुवर्तते, प्रायभवः इत्यर्थे सप्तम्यन्तात् अनादयः खादयः यथा यथं स्युः इति सूत्रार्थः।
व्याख्यान शब्दस्य प्रायशब्दस्य व्याख्यानं किमस्ति बाहुल्येन इति बाहुल्येन इति तत्र पश्यतु प्रायेण प्रायेण इत्यस्य व्याख्यानम् अस्ति किं बाहुल्येन बहुशः बहुशः भवति इत्यर्थः किं मराठी भाषायां वदति बहुधिक् इति वदति न बहुशः इत्यर्थे प्रायः प्रायेण भवति इत्यर्थे सृघ्ने प्रायेण बाहुल्येन भवति इत्यर्थे श्रौघ्नः इति शब्दः तत्रापि एवमेव अण् प्रत्ययः भवति अस्तु तत्र किमपि विशिष्टं किमपि नास्ति प्रायेण भवति इत्यर्थेपि प्रत्ययः भवन्ति उपजानु उपकर्ण उपनिवेष्टक् इति अग्रिमं सूत्रम् उपजानु उपकर्ण पुनः किमस्ति उपनीवि उपनीवि इति त्रयः शब्दाः उप जानोः समीपं कर्णयोः समीपं अपरं किमस्ति नीव्याः समीपं इति त्रयं तत्र एतेषु अर्थेषु किं भवति ठक् प्रत्ययः भवति ठक् प्रत्ययः जानु जानु इति पादस्य जानु इति जानु जानु इति घटना